लगाइए अब जल्दी। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। मोदिनः तृतीय कार्यकालारम्भे समाचरिता मन्त्रिमण्डलोपवेशनस्य प्रथमा मन्त्रणा खरीफ सस्यानां 14 उत्पादेषु न्यूनतम समर्थन मूल्यस्य वृद्धेः निर्णयः, महाराष्ट्रे पोत निर्माणं समेषु राज्येषु अथ केन्द्रशासित प्रदेशेषु फोरेन्सिक लैब इति प्रयोगशाला निर्माणस्य स्वीकृतिः सञ्जाता। प्रधानमन्त्री नरेन्द्र मोदी अद्य जम्मूकश्मीरं गच्छेत्। तत्र अनेकासां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च कुर्यात्। प्रधानमन्त्रिणः स्वागतार्थं तत्र सजवं सज्जताः समाचर्यमाणाः। तमिलनाडुराज्यस्य कल्लाकुरिचि इत्यत्र मदिरापानेन 25 जनानां मृत्युः, अनेके च चिकित्सालये सन्ति उपचर्यमाणाः। मुख्यमंत्री उक्तवान् यत् निगृहीताः अपराधिनः अधिकारिणः विरुध्य अपि कार्याचरणम्। परीक्षावधौ त्रुटिः सञ्जाता इति अवगम्य एनटीए इति परीक्षाभिकरणेन निरस्ता प्रवर्तमानमासस्य 18 दिनाङ्के निर्धारिता यूजीसी नेट इति परीक्षा केन्द्रीयान्वेषणाभिकरणं करिष्यति अन्वीक्षणम्। तत्रैव अद्य नीट यूजी इति परीक्षा प्रकरणे शीर्षन्यायालये समाचरेत् वादश्रवणम्। दिल्लीं तन्निकटवर्ति क्षेत्राणि च समेत्य सम्पूर्णे अपि उत्तरभारते प्रचण्डोष्णप्रकोपेण दुष्प्रभावितं जनजीवनम्। अत्युष्णतापमानमालक्ष्य स्वास्थ्यमन्त्रालयेन राज्येभ्यः प्रदत्ताः परामर्शाः। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य श्रीलंका यात्रायां भविष्यति। कोलंबो स्थले द्विपक्षीय सहयोगेन सम्बद्धेषु अनेकेषु प्रकरणेषु करिष्यति चर्चाम्। 20x20 विश्व चषक प्रतियोगितायाः शीर्षक्रमिके द्वन्द्वे दक्षिणाफ्रीका दलेन संयुक्तराज्यामेरिका दलं पराजितम्। अद्य भारत अफगानिस्तानयोः अथ वेस्ट इण्डीज इंग्लैंड दलयोः मध्ये भवेत् स्पर्धा। अधुना वार्ताः विस्तरेण। मोदिनः तृतीय कार्यकालस्य मन्त्रिमण्डलोपवेशने नैके महत्वपूर्णाः निर्णयाः स्वीकृताः। कृषकाणां हिते अस्य वर्षस्य कृते 14 शस्येभ्यः न्यूनतम समर्थन मूल्यं वर्धनाय स्वीकृतिः प्रदत्ता। केन्द्रीय मन्त्री अश्विनी वैष्णवः एतेषां निर्णयानां सूचनां ख्यापयन् उक्तवान् यत् धान इति शस्यस्य न्यूनतम समर्थन मूल्यं वर्धयित्वा अधुना 2300 रूप्यकाणि प्रति क्विंटल मितं कृतम् अस्ति। सर्वेषु 28 राज्येषु केन्द्रशासित प्रदेशेषु च नेशनल फोरेन्सिक साइंसेज यूनिवर्सिटी इत्यस्य प्रयोगशाला अपि स्थापयिष्यन्ते। वाराणस्याः लाल बहादुर शास्त्री अन्ताराष्ट्रिय विमानस्थानकस्य विस्तारः अपि भविष्यति इत्यपि निर्णयः गृहीतः। प्रधानमंत्री नरेन्द्र मोदी जून मासस्य 20 दिनाङ्के अर्थात् अद्य अथ 21 दिनाङ्के जम्मूकश्मीर यात्रायै यास्यति। अद्य सायं प्रधानमंत्री श्रीनगरे शेरे कश्मीर अन्ताराष्ट्रिय सम्मेलन केन्द्रे यूनः सशक्तीकरणं जम्मूकश्मीरस्य परिवर्तनम् इति कार्यक्रमे भागं ग्रहीष्यति। प्रधानमंत्री जम्मूकश्मीरे नैकासां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च करिष्यति। सः कृषिसम्बद्धक्षेत्रेषु प्रतिस्पर्धात्मकपरिष्कारपरियोजनायाः अपि शुभारम्भं करिष्यति। तत्रैव प्रधानमंत्री श्वः प्रातः श्रीनगरे SKICC इत्यत्र 10मे अन्ताराष्ट्रिय योग दिवस कार्यक्रमे भागं ग्रहीष्यति। प्रधानमंत्री एतस्मिन् अवसरे उपस्थितान् जनान् सम्बोधयिष्यति। ततः सः CYP इति योगसत्रे भागं ग्रहीष्यति। जम्मूकश्मीरे योगदिवसस्य सज्जता अन्तिमचरणे अस्ति। जम्मूकश्मीरस्य उपराज्यपालः मनोज सिन्हा उक्तवान् यत् प्रधानमंत्री नरेन्द्र मोदी श्रीनगरे अन्ताराष्ट्रिय योग दिवसाचरितुम् अत्र आगमिष्यति। एतदर्थं प्रशासनम् आयुष मन्त्रालयः च सम्मिल्य कार्यं करोति।
आदरणीय नरेंद्र मोदी जी अंतर्राष्ट्रीय योग दिवस के अवसर पर श्रीनगर आ रहे हैं। प्रशासन ने और आयुष मंत्रालय ने मिलकर के उसकी तैयारियां अच्छे ढंग से कर ली हैं। मुख्य कार्यक्रम डल लेक के किनारे SKICC के पास होगा। सभी जो 20 जिला केंद्र हैं वहाँ भी अच्छी संख्या में योग प्रेमी इकट्ठे होंगे और जो प्रोटोकॉल आयुष मंत्रालय ने बनाया है उस हिसाब से योग किया जाएगा। मेरा अनुमान है कि SKICC में जो मुख्य कार्यक्रम है वहाँ 7,000 के आसपास योग प्रेमी जुटेंगे। प्रधानमंत्री नरेंद्र मोदी गतदिने बिहारराज्ये राजगीरस्थलस्य नालन्दा विश्वविद्यालयस्य नवीनं परिसरम् उद्घाटितवान्। एतस्मिन् उद्घाटनसमारोहे 17 देशानां मिशन इति संस्थाप्रमुखान् समेत्य अनेके प्रतिष्ठिताः गणमान्याः उपस्थिताः अभवन्। अत्रान्तरे प्रधानमन्त्री नरेंद्र मोदी परिसरे पादपारोपणमपि कृतवान्। अवधेयं यत् नालन्दा विश्वविद्यालये निर्मिते एतस्मिन् नवीने परिसरे 40 कक्षा समन्वितं शैक्षणिक परिसरद्वयं 300 आसनक्षमता समन्वितं सभागारद्वयं प्रायः 550 छात्रक्षमतायुतम् एकं छात्रावासं समेत्य सौरसंयंत्र पेयजल शोधन संयंत्रादयः अनेकाः सुविधाः समाहिताः सन्ति। अत्रान्तरे प्रधानमंत्री नरेंद्र मोदी उक्तवान् यत् नालन्दायाः नवजागरणं विश्वाय भारतस्य सामर्थ्य परिचयं प्रदास्यति। शिक्षायाः विकासेन अर्थव्यवस्थायाः अथ संस्कृतेः मूलानि सुदृढानि भवन्ति। भारतं जगते शिक्षायाः ज्ञानस्य केन्द्रत्वेन भवेत् इत्येव अस्माकं लक्ष्यमस्ति इत्यपि प्रधानमंत्री उक्तवान्। अपने प्राचीन अवशेषों के समीप नालंदा का नवजागरण, ये नया कैंपस विश्व को भारत के सामर्थ्य का परिचय देगा। नालंदा बताएगा जो राष्ट्र मजबूत मानवीय मूल्यों पर खड़े होते हैं वो राष्ट्र इतिहास को पुनर्जीवित करके बेहतर भविष्य की नींव रखना जानते हैं। और साथियों, नालंदा केवल भारत के ही अतीत का पुनर्जागरण नहीं है, इसमें विश्व के, एशिया के कितने ही देशों की विरासत जुड़ी हुई है। प्रधानमंत्री नरेंद्र मोदी एतदपि कथितवान् यत् वर्तमानसमये जगतः दृष्टिः भारते अस्ति। भारतस्य युवसु अस्ति। बुद्धस्य एतेन भारतदेशेन सममेव जगत् मदर ऑफ डेमोक्रेसी इति भावनया सम्मिल्य उत्कर्षतां समीहते। इतः पूर्वं प्रधानमंत्री नरेंद्र मोदी प्राचीनं नालंदा विश्वविद्यालयम् अवलोकितवान्। अवधेयं यत् नालंदा विश्वविद्यालयस्य इतिहासेन समं गूढसम्बन्धाः सन्ति। प्रायः 1600 वर्षपूर्वं स्थापितः मूल नालंदा विश्वविद्यालयः विश्वस्य प्रथमा आवासीय विश्वविद्यालयेषु अन्यतमः अस्ति। तावत् 8 वर्षपूर्वं नालन्दायाः भग्नावशेषः संयुक्तराष्ट्ररिक्तस्थलत्वेन घोषितं गतः आसीत्। केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या नवदिल्ल्याम् आगामी सामान्य अर्थसंकल्पनापत्र सन्दर्भे अर्थशास्त्रिभिः सह परामर्शपरस्य उपवेशनस्य अध्यक्षतां कृतवती। एतस्मिन् उपवेशने केन्द्रीय वित्तराज्यमन्त्री पंकज चौधरी, वित्तसचिवः, आर्थिकप्रकरणानां वित्तीयसेवानां विभागानां सचिवाः, भारतप्रशासनस्य मुख्यार्थिकपरामर्शकाः अपि सम्मिलिताः आसन्।
तमिलनाडुराज्यस्य कल्लाकुरिचीत्यत्र अवैधमदिरापानेन 25 जनानां मृत्युः अभवत्। अनेके च चिकित्सालये उपचर्यमाणाः सन्ति। मुख्यमंत्री तत्र उक्तवान् यत् निगृहीताः अपराधिनः अधिकारिणः विरुध्य अपि तत्र कार्याचरणानि विधीयन्ते। तमिलनाडुराज्यस्य मुख्यमन्त्रिणा सञ्चारपटले एक्स इत्यत्र शोकः अपि प्रकटितः अस्ति। जम्मूकश्मीरस्य उधमपुरस्थ बाली तिर्ची अभयारण्ये भीषणाग्निः दुरापन्ना। अग्निं शमयितुं वने अभियानम् अनुवर्तमानमस्ति। एतस्मिन् अभियाने वनविभागः अग्निशामकविभागः च सम्मिल्य कार्यं कुरुतः। देशस्य राजधान्यां दिल्ल्यां तत्समीपस्थेषु क्षेत्रेषु च आतपकारणेन आक्रोशः व्याप्तः अस्ति। दिल्लीनगरे मे मासस्य 27 दिनाङ्कात् आरभ्य अधुना यावत् राम मनोहर लोहिया चिकित्सालये 45 जनाः अधिकतापमानकारणेन प्रवेशिताः सन्ति। तेषु अद्यावधि उष्णताघातेन 9 जनाः मृताः जाताः। दिल्ल्यां राजधानीक्षेत्रे च उष्णतायाः प्रकोपः अनुवर्तते इत्यभिधेयम्। स्वास्थ्यमन्त्रालयेन राज्येभ्यः तापघातस्य विषये दिङ्निर्देशाः अपि ख्यापिताः सन्ति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।